नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 61तमः श्लोकः अहमत्र पठामि। तानि सर्वाणि संयम्य युक्त आसीद मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। अथ श्लोकस्य पदच्छेदः। तानि सर्वाणि संयम्य युक्तः आसीद मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। अनन्तरं श्लोकस्य अन्वयः। तानि सर्वाणि संयम्य युक्तः मत्परः आसीद हि यस्य इन्द्रियाणि वशे तस्य प्रज्ञा प्रतिष्ठिता। अथ श्लोकस्य सारांशश्च। सर्वाण्यपि इन्द्रियाणि वशीभूत्वा निश्चयमानसः सन् वासुदेवनाम्ना मयि एव मनसः एकाग्रतां प्राप्य वर्तनीयम्। इत्थं यस्य इन्द्रियाणि स्वस्वाधीने वर्तन्ते अस्य प्रज्ञा स्थिरा भवति। धन्यवादः।